विष्णो वीर्याणि को वा कथयतु धरणेः कश्च रेणून्निमीते यस्यैवाङ्त्रयेण त्रिजगदभिमतं मोदते पूर्णसम्पत् योऽसौ विश्वानि दत्ते प्रियमिह परमं धाम

कृष्णाद जन्म यो वहदिह महतो वर्णये सोयमे प्रीतपूर्णो यशो त्वरितमिशरेत प्राप्य मंते पदम ते हे स्तोता कवींद्रा तमीह खलु चेतय द्वेत तैव व्यक्तम वेदस्य सारं प्रनुवत जननोपात लीला कथाभिः जानन्तस्यस्य नामानि अखिल सुखकराणि इति संकीर्तयद्वम विष्णु कीर्तना तव कलो महतः तत्त्वबोधं भजेयम् विष्णोः कर्माणि सम्पश्यत मनसि सदा ये हि स धर्मा न बध्नात् यानीन्द्रस्यैष भृत्यः च व्यातनोत् क्षेमकारी वीक्षन्ते योगसिद्धाः परपदमनिशं यस्य सम्यक् प्रकाशं विप्रेन्द्राजागरूकाः कृतबहुनुतयो यच्च निर्भासयन्ते नो जातोजायमानोऽपि च समधिगतः त्वन्महिं नोऽवसानम् देवश्रेयांसि विद्वान् प्रतिमुहुरपिते नाम शंसामि विष्णु तं त्वां संस्तौमि नानाविदनुति वचनैः अस्य लोकत्रयस्यापि ऊर्ध्वं विभ्राजमाने विरचित तत्र वैकुंठलोके आपः सृष्ट्यादिजन्याः प्रथम मयि विभो गर्भदेश दुस्वाय्य जीवा जलशयनहरे संगता भवत् प्रभो ते विमत पद्मेक दिक्पत्र यकलाु कनकि कर्णिकं लोकरूपम् हे लोकाः विष्णुरेत् भुवनमजनयत् तन्न जानीथ यूयं युष्माकं यन्तरस्तं किमपि तदपरं विद्यते विष्णुरूपम् विष्णुरूपं निहारप्रक्यमाया परिवृतमनसो मोहितानामरूपैः प्राणप्रीत्यैकतृप्ताः चरथमकपरा हन्तनेच्छामुकुन्दे मूर्धामक्ष्मां पदानां वहसि खलु सहस्राणि सम्पूर्य विश्वं तत्प्रोत्म्यापि तिष्ठन् परिमितविवरे भासिचित्तान्तरेऽपि भूतं भव्यं च सर्वं परपुरुषभवान् किञ्च देहेन्द्रियादिषु आविष्टो हि उद्गतत्वात् अमृतसुकरसं चानुभुङ्क्ष्ये त्वमेव यत्तु त्रैलोक्यरूपं दददपि च ततो निर्गतोऽनन्तशुद्धज्ञानात्मा वर्तसे त्वं तव खलु महिमा सोऽपि तावान् त्विमन्यत् स्तोकस्ते भाग एव अखिलभुवनतया दृश्यते त्रंशकल्पम् भूयिष्ठं सान्द्रमोदात्मकम् उपरी ततो भाति तस्मै नमस्ते अव्यक्तं ते स्वरूपं दुरधिगमतमम् तत्तु शुद्धैकसत्त्वं व्यक्तं चाप्येतदेव स्फुटममृतरसाम्भोदि कल्लोलतुल्यं सर्वोत्कृष्टामभीष्टां तदिह गुणरसेनैव चित्तं हरन्तीं मूर्तिं ते संश्रयेऽहम् पवनपुरपते पाहि मां कृष्णरोगात् पाहि मां कृष्णरोगात् नारायण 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 नारायणं नारायण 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 नारायणं नारायण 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 नारायण